శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमन्यवौतो दैशभे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. या तयुषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या या तवतया नो रुद्रमृडय. या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः यामिषुङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिधृताङ्कुरुमाहि पुरुषं जगदे शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असदे अद्यवोचदधिवक्ता प्रथमौ देव्योऽभिषगे अहि गुष्ट सर्वाञ्जम्भयन् सर्वा आश्चयातु धान्यः असौ यस्ताम्रो अरुणौत भभ्रुस्तु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै शागुं हेड ईमहे असव्यो वसर्पथि नीलग्रीभो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहं देव्यो करं नमः प्रमुञ्च धिन्वनत्वमुपयोरात्मयोर्जाम् याश्च देहस्तैषवः परासा भगवो वप अवदत्यधुनुस्वरं सहस्राक्षसदेषु दे निशीर्षण्याणां मुखा शिवो न सुमना भव युज्यन्तमर्कवर्धिनो विशल्यो बाणवागुं हुत अनेवन्नस्तेषवाहुरस्य निषङ्गतिः याचे धर्मे दुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वधस्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधायाना तथाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यशिषुस्तभाय अस्मन्निवेदम् शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च धनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रधरणाय जोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शिष्याय च पन्याय च नमः सिकत्याय च प्रभाक्याय च. त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात्.
यक्षञ्चमे मयश्चमे प्रियञ्चमे रामश्चमे कामश्चमे सोमरसश्चमे भद्रञ्चमे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धत्ताच मे श्रेमश्च मे धुतुश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञातृञ्च मे सूश्च मे प्रसूश्च मे श्रेरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शूषा च मे सुदिनञ्च मे जातवेदसे सुनवामसो ममराधीयतो निदहादिवेदः सनः परिषदु दुर्गाणि विश्वानावे वसुन्दरदिताध्यग्ने तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीकम् शरणमहम् प्रपद्ये सुदर्शनसे नमः अग्ने त्वम् बालयानुभ्यो अस्मान् दस्तिभिर्दुर्गानि विश्वा ओश्च पृथिवी बहुलानुर्वे भवादोगायतनयाययोः विश्वाणि नो दुर्गः जातवेदस्सिन्धुन्ननामादुरितादिवर्षे अग्ने त्रिवन्मनसा गृणानोऽस्माकम् बोध्यमितातनूनाम् हृतराजतकम् सहमानवग्रमग्निकम् सुवरमाध्यतस्थात् सनः परिषदु दुर्गाणि विश्वासामध्ये भोवदुरिताध्यग्ने रत्नोषिकमेढ्योद्वरेषु धनात्वः दानव्यजसि पाञ्चाग्नेर्धनमम् विप्रयस्वास्मभ्यम् दशोभगमायजस्व गोभिर्दुष्टमहिजो निषिग्धम् तवेन्द्रविष्णोर्णसञ्चरेव आगस्य वृष्टमपि संवसानो वैष्णवीम् लोकहिमादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेणैके मृतत्वमानसो हरेण नाकम् निहितम् गुहायाम् विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयशुद्धसत्त्वा ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दह्रम् विपापम् परमेष्मभूतम् यत्पुण्डरीकम् पुरमध्यसग्रस्तम् तत्रापि दह्रम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् स्वरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरीनस्य यः परस्य महेश्वरः शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्याम् परिपालयन्त्याम् न्यायेन मार्गेण महीम् महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः जय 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 हे गजानना
सत्य धर्म शांति प्रेम सबको दीजो, धर्म शांति प्रेम सबको दीजो, धर्म शांति प्रेम सबको दीजो, धर्म शांति प्रेम सबको दीजो। सत्य धर्म शांति प्रेम स्वरूप आप है, सत्य धर्म शांति प्रेम स्वरूप आप है, धर्म शांति प्रेम जीवन का मर्म है, सत्य धर्म शांति प्रेम जीवन का मर्म है, सत्य धर्म शांति प्रेम जीवन का मर्म है, सत्य धर्म शांति प्रेम जीवन का मर्म है। सबको दीजो, धर्म शांति प्रेम सबको दीजो, धर्म शांति प्रेम स्वरूप आप है, सत्य धर्म शांति प्रेम स्वरूप आप है, धर्म शांति प्रेम जीवन का मर्म है, सत्य धर्म शांति प्रेम जीवन का मर्म है। गुरुदेव गुरुदेव
साई बाबा
समस्तलोक सुखिनो भवन्तु समस्तलोक सुखिनो भवन्तु समस्तलोक सुखिनो भवन्तु शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।